गौहती श्रीकामरूपिणीदेव्यै नमः। ओं जातवेदसे सुनवामः निलुपयम्म जातवेदसे सुनवामः सोममरादिहतो निदहाति वेदः स नः परुषदति दुर्गाणि विश्वानावेव शुन्धं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचिनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूष्य पृथिवी बहुदानभुर्वी भवातोकायतनयाय संयोः विश्वानि नो दुर्गः जातवेदश्युन्धं न नावादुरितादिवर्षे अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यदितातनूनां पृतनाजितगुं सहमानमग्रमग्रिगुं हवेम परमासधस्तादु स नः परुषदति दुर्गाणि विश्वाक्षामद्देवोदृतात्यग्निः भ्रत्रोषिकमेड्यो अध्वरेषु सनाच्यहोता न व्यच्छसत्से स्वाञ्चाग्ने तनवं विप्रयस्मास्मभ्यञ्जसौभगामा यजस्व गोभिर्जुष्टं मयि ज्योतिषक्तं तवेन्द्रविष्णोर्दसञ्चरेम नाकस्य पृष्ठमभि संवसानं वैष्णवीं लोकहमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात्। श्री गौहती कामरूपिणी देव्यै नमः। అమావాస్య సందర్భంగా కామరూపిణి అమ్మవారికి అభిషేక మహోత్సవం జరుగుతోంది. అందరూ కూడా అమ్మవారిని చూసి అందరూ ఆశీస్సులు పొంది సుఖంగా ఉండాలని కోరుకుంటున్నాం. సర్వే జనాః సుఖినో భవంతు.